ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ. ಓಂ ಸಾಯಿ ಕ್ರಿಯೇಷನ್ ಪ್ರಸ್ತುತಪಡಿಸ್ತಾ ಇರುವಂತಹ ಭಕ್ತಿ ಸಂಜೀವಿನಿ ಆಧ್ಯಾತ್ಮಿಕ ವಾಹಿನಿಗೆ ತಮಗೆಲ್ಲರಿಗೂ ಸ್ವಾಗತ. ಕರಾವಳಿಯಲ್ಲಿ ವಿಶೇಷವಾಗಿ ಕೃಷ್ಣ ಹುಟ್ಟಿದ ದಿನವನ್ನ, ಕೃಷ್ಣ ಜನ್ಮಾಷ್ಟಮಿಯನ್ನ ಅದ್ಧೂರಿಯಾಗಿ ಆಚರಿಸ್ತೇವೆ. ಕರಾವಳಿಯ ಸುಮಾರು ಭಾಗಗಳಲ್ಲಿ ಕೃಷ್ಣನ ಅಷ್ಟಮಿಯನ್ನ ಹಾಗೆ ಮೊಸರು ಕುಡಿಕೆಯನ್ನ ಅದ್ಧೂರಿಯಾಗಿ ಆಚರಿಸ್ತಾ ಬರುವಂಥದ್ದು ಇಡೀ ದೇಶವೇ ತಿರುಗಿ ನೋಡುವಂತೆ ಮಾಡುವಂತಹ ಕ್ಷಣ ಅದು. ಅದರಲ್ಲೂ ಕೂಡ ನಮ್ಮ ಅತ್ತಾವರದಲ್ಲಿ ಸಾವಿರಾರು ವರ್ಷದ ಇತಿಹಾಸ ಇರುವಂತಹ ಶ್ರೀ ಚಕ್ರಪಾಣಿ ಗೋಪಿನಾಥ ದೇವಸ್ಥಾನ ಅತ್ತಾವರ ಎಲ್ಲರ ಒಂದು ಕಣ್ಮನ ಸೆಳೆಯುವಂಥದ್ದು. ಆ ಸಂದರ್ಭದಲ್ಲಿ ವಿಶೇಷವಾಗಿ ಇದನ್ನ ಎಲ್ಲರೂ ಕೂಡ ಒಪ್ಪಲೇಬೇಕು. ಪ್ರತಿದಿನ ಕೃಷ್ಣನ ಆರಾಧನೆ ಮಾಡುವಂತ ಈ ದೇವಸ್ಥಾನ ಅಷ್ಟಮಿಯಲ್ಲೂ ಕೂಡ ವಿಶೇಷ ರೀತಿಯ ಪೂಜೆ ಪುನಸ್ಕಾರವನ್ನ ಮಾಡ್ತಾ ಬರ್ತಾ ಇದೆ. ಅದರಲ್ಲೂ ಕೂಡ ಲಕ್ಷ ತುಳಸಿ ಅರ್ಚನೆ, ಹಾಗೆ ಬಲಿ ಪೂಜೆ, ಹಾಗೆ ಉತ್ಸವ ಪೂಜೆ ಇದೆಲ್ಲವೂ ಕೂಡ ಈ ದೇವಸ್ಥಾನದಲ್ಲಿ ಕಂಡು ಬರುವಂಥದ್ದು. ನಾವು ನೋಡದಿದ್ರೆ ಅದು ನಮ್ಮ ದೌರ್ಭಾಗ್ಯ ಅಂತಾನೆ ಹೇಳ್ಬೋದು. ಆ ಕ್ಷಣಗಳನ್ನ ನೋಡುವಂತಹ ಭಾಗ್ಯ ಭಕ್ತಿ ಸಂಜೀವಿನಿ ನಿಮ್ಗಾಗಿ ಮಾಡ್ತಾ ಇದೆ. ಸೊ ವಿಜುವಲ್ಸ್ ಬರ್ತಾ ಇದೆ, ನೋಡ್ಕೊಂಡು ಬನ್ನಿ.
कवित विक्रमाय नमः कारणेमनिघ्ने नमः वीराय नमः शौर्ये नमः शूरजनेश्वराय नमः ओं त्रिलोकात्मने नमः त्रिज्ञाय नमः ओं ब्राह्मणप्रियाय नमः महाक्रमाय नमः महाकर्मणे नमः महातेजसे नमः महोरगाय नमः महाकृतवे नमः महायज्ञे नमः महायज्ञाय नमः महाहविषे नमः स्तव्याय नमः स्तवप्रियाय नमः स्तोत्राय नमः ओं पूर्णाय नमः पूर्वयत्रे नमः पुण्याय नमः पुण्यकीर्तये नमः मनामयाय नमः मनोजवाय नमः तीर्थकराय नमः वसरेदसे नमः वसप्रदाय नमः वसप्रदाय नमः वासुदेवाय नमः वसवे नमः वसमनसे नमः महिषे नमः सत्कदये नमः सत्कृतये नमः सत्ताये नमः सद्बोधये नमः शूरसेनाय नमः बुद्धिश्रेष्ठाय नमः सन्निवासाय नमः श्रियामनाय नमः भूतावासाय नमः वासुदेवाय नमः सर्वासुरण्याय नमः मनलाय नमः दर्पग्ने नमः दर्पदाय नमः दृप्ताय नमः दुर्धराय नमः अपराजिताय नमः विश्वमूर्तये नमः महामूर्तये नमः दीप्तमूर्तये नमः मूर्तिमते नमः अनेकमूर्तये नमः अव्यक्ताय नमः शुद्धमूर्तये नमः ममेकाय नमः नैकाय नमः सवाय नमः काय नमः कस्मै नमः यस्मै नमः तस्मै नमः पदायान्तमाय नमः लोकबन्धवे नमः लोकनाथाय नमः माधवाय नमः भक्तवत्सलाय नमः कर्णवर्णाय नमः हेमाङ्गाय नमः पराङ्गाय नमः चन्दनाङ्गदिने नमः वीरघ्ने नमः विषमाय नमः शून्याय नमः हृदाशिषे नमः मचलाय नमः चलाय नमः अमानिने नमः मानदाय नमः मान्याय नमः त्रिलोकदते नमः सुमेधसे नमः हेतजाय नमः धन्याय नमः सत्त्ववेदसे नमः
ಗಂಗಾದೇವಿ ಆದ್ಯಂತ ಮಹಾಗೌರಿ ಮಹಾಶಕ್ತಿ ಶ್ವದ್ಮಾಸನ ಸ್ಥಿತೇ ದೇವಿ ಪರಬ್ರಹ್ಮ ಸ್ವರೂಪಿಣಿ ಪರಮೇಶ್ವರಿ ಜಗನ್ಮಾತಾ ಮಹಾಲಕ್ಷ್ಮಾಷ್ಟಮಿ
ಇಲ್ಲುಂಟಾ ಬೇರೆ ಬೇರೆ ತಟ್ಟೆ वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् प्रसन्नार्घ्यपूजां समर्पयामि क्षुद्रामराजपूजां अक्षतां समर्पयामि स्वस्ति पूर्वोच्चरदेवन्दनविशेषविष्णायां शुभातीतौ श्रीगोपीनाथस्य गुणानुग्रहफलप्रदानोत्तमविषये ॐ देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटिब्रह्माण्डनायका श्री गोपी ऋग्वेद प्रिया ऋग्वेद सेवा अवधारय ओम तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः दिवेव चक्षुराततं तद्विप्रासो विपन्यवो जागृवां सस्समिन्धते विष्णोर्यत्परमं पदं नूमर्तोदयते स निष्यन्यो विष्णव उर्गाय यदाशत प्रयस्सत्रा च मनसा यजात एतावन्तं नर्यभाविवासाद त्वं विष्णो सुमतिं विश्वजन्यामप्रयुतामेव यावो मतिन्दाः पर्चो यथा न सुवितस्य भूरेरश्वावतः पुरुश्चन्द्रस्य धायः कृर्देवः पृथिवीमेष एतां विचक्रमेषु तर्च सम्महित्वा प्रविष्णुरस्तु तपसुस्तवीयान् तपसा युजामि जहि शत्रून् ॐ उषट्ते विष्णवासः कृणोमि तन्मे जुषस्व शिपिविष्टहव्यं वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पादस्वस्तिभिः सदा नः ॐ स्वस्ति देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटिब्रह्माण्डनायका यजुर्वेदप्रिया यजुर्वेदसेवाम् अवधारय विषेत्कोर्जेत्वा वायवस्थो वायवस्थदेवोऽवस्सविता वार्पयतु श्रेष्ठतमाय कर्मण आप्यायद्धमग्नया देवभागमूर्जस्वते स्वयस्वते प्रजावतेर्नमेव अयक्ष्मामावस्तेन ईशतभागशकं सौरुद्रस्य हेतिः परिवोर्णक्तु ध्रुवा अस्मिन् गोपतो स्यादवह्वीर्यजमानस्य विशोन् पाहि ॐ स्वस्ति ॐ देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटिब्रह्माण्डनायका सामप्रिया सामवेदसेवाम् अवधारय ॐ एतत्सामगायन्नास्ते हा ऊहा ऊहा ऊ अहमन्नादो अहमन्नादो अहमन्नादः अहग्श्लोककृतः श्लोककृतः श्लोककृत अहमस्मि प्रथमजारुतास्य अहमन्नमन्न वदन्तमेवास्मि ॐ स्वस्ति देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटिब्रह्माण्डनायका अथर्ववेदप्रिया अथर्वसेवाम् अवधारय एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं तदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः स्फूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः ॐ स्वस्ति देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटिब्रह्माण्डनायका
शास्त्रप्रिया शास्त्रसेवाम् अवधारय ॐ अयवुण्ड्रलक्ष्ये ॐ अयौच्छयवरण्लं यमगणनं गजभै घटदश्जपगणदश्खते माहेश्वराणि सूत्राणि व्याख्यास्यामः ॐ स्वस्ति देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटिब्रह्माण्डनायक पुराणप्रिया पुराणसेवाम् अवधारय शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये मेघश्यामं पीतकोशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्यापेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहेशाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु ॐ स्वस्ति देवदेवोत्तमः देवता सार्वभौमा अखिलाण्डकोटिब्रह्माण्डनायक अष्टकप्रिया अष्टकसेवाम् अवधारय हरे देवी महालक्ष्मी नमोस्तुते सिद्धिबुद्धिप्रदे देवी बुद्धिमुक्तिप्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगयुगे योगसम्पूर्तिराम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्माता महालक्ष्मी नमोस्तुते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्माता महालक्ष्मी नमोस्तुते महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमानरः सर्वसिद्धिमवाप्नोति शान्तिं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकाले पठे नित्यं धनधान्यसमन्वितम् ತೊರೆದು ಜೀವಿಸಬಹುದೇ ಹರಿ ನಿನ್ನ ಚರಣಗಳ ಬರಿದೆ ಮಾತೆಗಿಂದು ಹರಿದು ಬೇಡುವೆನೆ ತೊರೆದು ಜೀವಿಸಬಹುದೇ ಹರಿ ನಿನ್ನ ಚರಣಗಳ ಬರಿದೆ ಮಾತೆಗಿಂದು ಹರಿದು ಬೇಡುವೆನಯ್ಯ ತೊರೆದು ಜೀವಿಸಬಹುದೇ ಹರಿ ನಿನ್ನ ಚರಣಗಳ ತಾಯಿ ತಂದೆಯ ಬಿಟ್ಟು ತಪವ ಮಾಡಲು ಬಹುದು ತಾಯಿ ತಂದೆಯ ಬಿಟ್ಟು ತಪವ ಮಾಡಲು ಬಹುದು ದಾಯಾದಿ ಬಂಧುಗಳ ಬಿಡಲು ಬಹುದು ರಾಯತಾ ಮುನಿದರೆ ರಾಜ್ಯವನ್ನೇ ಬಿಡಬಹುದು ಕಾಯ ಜಾಪಿತ ನಿನ್ನ ಘಳಿಗೆ ಬಿಡಲಾಗದು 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 ತೊರೆದು ಜೀವಿಸಬಹುದೇ ಹರಿ ನಿನ್ನ ಚರಣಗಳ ಒಡಲು ಹಸಿಯಲು ಅನ್ನವಿಲ್ಲದಲೇ ಇರಬಹುದು ಪಡೆದ ಕ್ಷೇತ್ರವ ಬಿಟ್ಟು ಹೊರಡಬಹುದು ಮಡದಿ ಮಕ್ಕಳ ಕಡೆಗೆ ತೊಲಗಿಸಿಯೇ ಬಿಡಬಹುದು ಕಡಲೊಡೆಯ ನಿನ್ನಡೆಯ ಹಳಿಗೆ ಬಿಡಲಾಗದು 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 ತೊರೆದು ಜೀವಿಸಬಹುದೇ ಹರಿ ನಿನ್ನ ಚರಣಗಳ ತೊರೆದು ಜೀವಿಸಬಹುದೇ ಹರಿ ನಿನ್ನ ಚರಣ
ಬೆಳಗು ಪೀತಾಂಬರ ರವಿಶತ ಕಿರಣ ಕಡಗನು ಪುರನಿಟ್ಟಗಳನಿಟ್ಟ ಚರಣ ಒಡೆಯ ಶ್ರೀ ಪುರಂದರ ವಿಠಲನ ಕರುಣ ಕೃಷ್ಣಮೂರ್ತಿ ಕಣ್ಣ ಮುಂದೆ ನಿಂತಿದಂತೆ ವೇಣುನಾಥ ಸೇವಾಂ ಅವಧಾರಯ.
ದೇವದೇವೋತ್ತಮ ದೇವತಾ ಸಾರ್ವಭೌಮ ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕ ಶಂಖನಾದ ಪ್ರಿಯ ಶಂಖ ಶೈವಾಂ ಅವಧಾರಯ. ಸ್ವಸ್ತಿ ದೇವದೇವೋತ್ತಮ ದೇವತಾ ಸಾರ್ವಭೌಮ ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕ ವಾದ್ಯಪ್ರಿಯ ವಾದ್ಯ ಸೇವಾಮವಧಾರಯ. पुष्पाक्षतान् समर्पयामि. ओम सहस्राक्षेण शतशारदेन शतायुषा हविषाहार्षमेनं शतं यथेवं शरदो न यातीन्द्रो विश्वस्य दुरितस्य पारं शतं जीव शरदो वर्धमानः शतं हे हेमन्तान् शतं वसन्तान् शतमिन्द्राग्ने सविता बृहस्पतिः शतायुषा हविषेमं पुनर्दुः आहारशन्त्वा पुनरागाः पुनर्नवाम् सर्वांगः सर्वन्ते चक्षुः सर्वमायुष्यते विदं सर्वस्याप्त्यै सर्वस्य चित्यै सर्वमेव तेनाप्नोति सर्वं जयते. दद्यास्म हव्यैर्नमसोपसद्या मित्रं देवं मित्रधेयन्नोऽस्तु अनोराधान् हविषा वर्धयन्तः शतं जीवेम शरदस्स वीराः. नवो नवो भवति जायमानोऽह्नाः केतुर्षसामेऽप्यग्रम् भागं देवेभ्यो विदधात्यायन्त्र चन्द्रमाः स्थिरते दीर्घमायुः. ओम स्वस्ति. यावच्छक्ति ध्यानादि विचार पूजाराधन करुणा भगवान् सर्वात्म श्री स्वस्ति नो स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देवीरितिरर्वणाः स्वस्ति भूषा सुरो दधातु नः स्वस्ति द्यावा पृथिवी सुचेतना स्वस्ते वायो प्रवामहे सोमं स्वस्ति भुवनस्य यस्पदेः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवावन्त्रभवः स्वस्तये स्वस्ति नो रुद्रः पात्रं हसः स्वस्ति मित्रलता घनता जानता संगमे महे स्वस्ति अनन्तार्क्ष्यवरिष्ठनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रसकं समत्सु बृहद्यशो नाम विमारुहेम अम्होम च माङ्गिरसङ्गयञ्च स्वस्त्या प्रेयं मनसा जतार्क्ष्यं प्रयतवाणि शरणं प्रपद्ये स्वस्ति सम्बाधेष्वभयन्नो अस्तु देह
सर्वस्याप्ये सर्वस्य ते सर्वमेवेनाप्नो सर्वं जयति यो वेदादोसरः प्रोक्तं वेदान्ते च प्रतिष्ठितः तस्य प्रगतिरेनस्य परस्महेश्वरमन्त्रोष्पाञ्जनं नमस्कारान् समर्पयामि नारायणाय देवाय धीमहि तन्नो स्तुतिः नारायणाय देवाय धीमहि पुष्पाणि समर्पयामि कायेन वाचा
ಅಷ್ಟಮಿ ದಿನ ಎಲ್ಲ ಕಡೆ ಪ್ರಯಾಣಿಸುವ ನಾವು ಎಲ್ಲ ದೇವಸ್ಥಾನಗಳ ಭೇಟಿ ಮಾಡುವಂಥದ್ದು ಅಸಾಧ್ಯ. ಅದರಲ್ಲೂ ಕೂಡ ಈ ಒಂದು ಪುಣ್ಯ ಸ್ಥಾನದಲ್ಲಿ ನಡೆದಂತಹ ಪೂಜೆ ಪುನಸ್ಕಾರಗಳನ್ನು ನೋಡುವಂತಹ ಭಾಗ್ಯ ಭಕ್ತಿ ಸಂಜೀವಿನಿ ನಿಮಗಾಗಿ ಮಾಡಿಕೊಟ್ಟಿತು. ವಿಡಿಯೋ ಇಷ್ಟ ಆಗಿದ್ರೆ ವಿಡಿಯೋವನ್ನು ಶೇರ್ ಮಾಡಿ, ಹಾಗೆ ಭಕ್ತಿ ಸಂಜೀವಿನಿ ವಾಹಿನಿಯನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡೋದನ್ನು ಮರಿಬೇಡಿ. ಇಷ್ಟು ಹೊತ್ತು ಕಾಂಟೆಂಟನ್ನು ನೋಡಿದಂತಹ ಎಲ್ಲರಿಗೂ ಧನ್ಯವಾದಗಳನ್ನು ಹೇಳ್ತಾ ಮತ್ತೊಂದು ವಿಶೇಷ ಎಪಿಸೋಡ್ನ ಜೊತೆಗೆ ನಾನು ನಿಮ್ಮ ಮುಂದೆ ಬರ್ತೀನಿ. ಅಲ್ಲಿವರೆಗೂ ನೋಡ್ತಾ ಇರಿ ಭಕ್ತಿ ಸಂಜೀವಿನಿ ಆಧ್ಯಾತ್ಮಿಕ ವಾಹಿನಿ. ನಮಸ್ಕಾರ.